चन्द्रशेखर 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 पाहि मां चन्द्रशेखर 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 रक्ष मां रत्नसानुसरासनं रजिताद्रिशृङ्गनिकेतनं सिञ्जनीकृतपन्नगेश्वरमाच्युतानलसायकं क्षिप्रदग्धपुरत्रयं त्रिदिशालयैरभिवन्दितं चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः पञ्चपादपपुष्पगन्धपदाम्बुजद्वयशोभितं पाललोचनजातपावकदग्धमन्मदविग्रहं भस्मदिग्धकळेभरं भवनासनं भवमव्ययं चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः मत्तवारणमुख्यचर्मकृतोत्तरीयमनोहरं पङ्कजासनपद्मलोचन पूजिताङ्घ्रिसरोरुहं देवसिन्धुतरङ्गसीकरसिक्तशुभ्रजटाधरं चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः यक्षराजसकं शुभाक्षहरं भुजङ्गविभूषणं शैलराजसुतापरिष्कृत चारुवामकळेभरं क्वेळनीलगलं परस्वधारिणं मृगधारिणं चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः कुण्डलीकृतकुण्डलेश्वर कुण्डलं वृषवाहनं नारदादिमुनीश्वरस्तुत वैभवं भुवनेश्वरम् अन्धकान्तकमाश्रितामरपादपं समनान्तकं चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः भेषजम्बवरोगिणामखिलापदामपहारिणं दक्षयज्ञविनाशनं त्रिगुणात्मकं त्रिविलोचनं भुक्तिमुक्तिफलप्रदं सकलाङ्गसङ्गनिबर्हणं चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः भक्तवत्सलमर्चितं निधिमक्षयं हरिदम्बरं सर्वभूतपतिं परात्परमप्रमेयमनुत्तमम् सोमवारिनभूतासन सोमपानिखिलाकृतिं चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः विश्वसृष्टिविदायिनं पुनरेव पालनतत्परं संहरन्तमपि प्रपञ्चमशेषलोकनिवासिनं क्रीडयन्तमहर्निशं गणनादयोध समन्वितं चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः मृत्युभीतमृकुण्डुसुनोकृतस्तवं शिवसन्निधौ यत्र कुत्र च यः पठेन्न हि
तस्य मृत्युभयं भवेत्। पूर्णमायुररोगतामखिलार्थसम्पदमादरम् चन्द्रशेखर एव तस्य ददाति मुक्तिमयत्नतः।